ॐ कृशोदरी महाचण्डी मुक्तकेशी बलिप्रिये कुलाचार प्रसन्नास्यै नमस्ते शङ्करप्रिये। घोरदंष्टे कोटराक्षी कीटी शब्दप्रसादिनी घूर घोरो रवास्फारे नमस्ते चित्तवासिनी। बन्दूको पुष्पसङ्काशे त्रिपुरे भयनाशिनी भाग्योदय समुत्पन्ने नमस्ते वरवन्दिनी। जय देवी जगद्धात्री त्रिपुराद्ये त्रिदेवते भक्त्यभ्यो वरदे देवी महिषग्नि नमस्तुते। घोरविघ्नविनाशाय कुलाचार समृद्धये नमामि वरदे देवी मुण्डमाला विभूषणे। रक्तधारा समाकीर्णे करकाञ्ची विभूषिते सर्वविघ्न हरे काली नमस्ते भैरवप्रिये। नमस्ते दक्षिणामूर्ते काली त्रिपुरभैरवी भिन्नाञ्जनाचय प्रख्ये प्रवीण शवसंस्थिते। गलत्सनितधाराभि स्नेनारुण सरूरहे पिनन्नत कूचद्वन्द्वे नमस्ते घोरदक्षिणे। आरक्तमुखसन्ताभि नेत्रालिभिर्विराजिते शबद्वयकृतदंशे नमस्ते मदविहले। पञ्चाशनमुण्डघटितमाला लोहित लोहिते नानामणिविषभाड्ये नमस्ते ब्रह्मसेविते। शवास्थिकृतकेयूर शङ्खकङ्कणमण्डिते शववक्षसमारूढे नमस्ते विष्णुपूजिते। शवमांसकृतग्रासे सौहासे मुहुर्मुहुर् मुखशीघ्रस्मितमोदे नमस्ते शिववन्दिते। खड्गमुण्डधरे वामे सभ्ये भयवरप्रदे दत्तरे च महारौद्रे नमस्ते चण्डनायिके। त्वां गतिं परमादेवी त्वां माता परमेश्वरी त्राहि मां करुणासाद्रे नमस्ते चण्डनायिके। नमस्ते कालिके देवी नमस्ते भक्तवत्सले मूर्खतां हर मे देवी प्रतिभा जयदायिनी। गद्यपद्यमयीं वाणीं तर्कव्याकरणादिकम् अनधितगतां विद्यां देहि दक्षिणकालिके। जयं देहि सभामध्ये धनं देहि धनागमे देहि मे चिरजीवित्वं कालिके रक्ष दक्षिणे। राज्य देहि यशो देहि पुत्रान् धनं तथा देहान्ते देहि मे मुक्तिं जगन्मातो प्रसीद मे। ॐ मङ्गला भैरवी दुर्गा कालिका त्रिदशेश्वरी उमा हैमवती कन्या कल्याणी भैरवेश्वरी काली ब्राह्मी च माहेशी कौमारी वैष्णवी तथा वाराही बासली चण्डी तं जगन्मनय सदा। उग्रतारेति तारेति शिवत्यजटेति च लोकोत्तरेति कालिके गीयते कृतिभिः सदा। यथा काली तथा तारा तथा छिन्ना च कुल्लुका एकमूर्तिश्चतुर्भेद देवी त्वां कालिका पुरा। एकोदित्रिविधा देवी कोटिधनन्तरूपिणी अङ्गाङ्गीं करिणामो भेदै कालिकेति प्रगीयते। शम्भु पञ्चमुखेनैव गुणानुवर्तुनते समः चापुल्लै यत्कृतं स्तोत्रं हमस्य वरदा भव। प्राणान् रक्ष यशो रक्ष पुत्रान् दरान् धनं तथा सर्वकाले सर्वदेशे पाहि मां दक्षिणा कालिके। यः संपूज्य पठे स्तोत्रं दिवा वा रात्रिसन्ध्यो धनं धान्यं तथा पुत्रं लभते नात्र संशयो। इति महाकालविरचितं श्रीमद्दक्षिणाकालिका स्तोत्रं समाप्तम्।